च भाषाशिक्षणस्य सामान्यसिद्धान्ता शिक्षणसूत्राणि च। एकम सिद्धान्ताः क प्रकृतिवादी सिद्धान्तः, ख अभ्यासस्य सिद्धान्तः, ग रुचेः सिद्धान्तः, घ भावनात्मक अभिव्यक्तेः सिद्धान्तः, एकता सहभागितायाश्च सिद्धान्तः। आधुनिकपरिवेशे मनोविज्ञानस्य प्रभावः प्रतिदिनं वरीवर्धते। मनोविज्ञानस्य क्षेत्रे भाषाशिक्षणस्यापि अनुसन्धानं प्रचलते। एतेन अनुसन्धानेन प्राप्ताः केचन निष्कर्षाः अत्युत्तमाः संस्कृतशिक्षणे अपि प्रयोक्तुं शक्यन्ते। कस्यापि कार्यस्य निर्वहणात् पूर्वम् उद्देश्यानां निर्धारणं यथा आवश्यकं, तस्य कार्यस्य निर्वहणेन सम्बद्धायाः प्रक्रियायाः सिद्धान्तानां ज्ञानमपि तथैव आवश्यकम्। सिद्धान्तज्ञानेन प्रक्रियानिर्वहणं सुगमं, रोचकञ्च भवति। अस्याः प्रक्रियायाः अपि केचित् सिद्धान्ताः सन्ति। एतदर्थं संस्कृतभाषाशिक्षणस्य प्रारम्भात् पूर्वं तेषां सामान्यसिद्धान्तानां ज्ञानमत्यावश्यकं वर्तते। भाषयति या सा भाषा भावाभिव्यक्तेः सर्वोत्तमं साधनं भवति। भापा अनुकरणेन अभ्यासेन च शिक्ष्यते। विचाराणाम् अभिव्यक्तेः भाषा सशक्तमाध्यमा अस्ति। संस्कृतं भारतीयसमाजस्य एका प्रधानभाषा। आधुनिकभारतीयभाषासु अधिकांशाः विश्लेषणात्मकाः, परं संस्कृतं संश्लेषणात्मकभाषा अस्ति। अयं व्याकरणनिष्ठा भाषा अस्ति। शुद्धसंस्कृतस्य अवगमने, भाषणे, लेखने च व्याकरणमनिवार्यं भवति। भाषायाः एताः विशेषताः संस्कृतभाषायामपि तथैव घटिताः भवन्ति यथा अन्यभाषासु। संस्कृतभाषायाः शिक्षणम् अनेकेषु मनोवैज्ञानिक-व्यावहारिक-सिद्धान्तेषु च आधारितम् अस्ति। संस्कृतशिक्षणस्य सामान्यसिद्धान्ताः एकं स्वाभाविकता, द्वे अभ्यासः, त्रीणि रुचिः, चत्वारि सक्रियता, पञ्च मौखिककार्यः, षट् अनुपातक्रमः, सप्त बहुमुखीस्वतन्त्रता, अष्ट वैयक्तिकविभिन्नता। एते सामान्यसिद्धान्ताः संस्कृतशिक्षणे सहायकाः भवन्ति। क प्रकृतिवादी-सिद्धान्तः स्वाभाविकतायाः सिद्धान्तः। भाषाध्ययनप्रवृत्तिः मानवजीवनस्य एका स्वाभाविकी प्रवृत्तिः अस्ति। छात्राः भाषां शिक्षयितुम् उत्सुकाः भवन्ति। यदि शैशवे एव संस्कृतशिक्षणस्य प्रयासः क्रियते तर्हि छात्रः अनायासं संस्कृतमधीते। सः स्वमित्राणां भाषाः, प्रतिवेशिनां भाषाः तथा विद्यालये पाठ्यक्रमे निर्धारिताः भाषाः सरलतया अवगन्तुं समर्थो भवति। कस्याः अपि भाषायाः शिक्षणाय चतुर्णां कौशलानां स्वाभाविकक्रमः वर्तते: श्रवणं, भापणं, पठनं, लेखनं च। संस्कृतभाषाम् अध्यापयितुं विद्यालये तादृशं वातावरणं कल्पनीयं, येन छात्राः अनायासं संस्कृतं प्रति आकृष्टयः भवेयुः। संस्कृतमयवातावरणनिर्माणाय प्रतिदिनं सरलश्लोकानां, बालगीतानां च सस्वरवाचनं कारयेत्। संस्कृतशिक्षणे अपि स्वाभाविकी प्रवृत्तिः उपयुक्ता स्यात्। तदर्थं कक्षायां बहिश्च तादृशं वातावरणम् उत्पादनीयं, यत्र बालकाः संस्कृतं भाषितुं स्वभावतः प्रेरिताः स्युः। संस्कृतशिक्षकाः सरलसंस्कृते स्वविचारान् अभिव्यञ्जयितुं छात्रान् उत्साहितान् कुर्युः। ख अभ्यासस्य सिद्धान्तः। भाषा विज्ञानं तु वर्तते एव एका कला अपि अस्ति। अन्यकलावत् भाषाध्ययने अपि अभ्यासस्यावश्यकता भवति। संस्कृतभाषाशिक्षणे अभ्यासस्य महती आवश्यकता। पाठस्य शुद्धोच्चारणसहितः पुनः पुनः अभ्यासः करणीयः। रुचिपूर्वकम् अभ्यासः करणीयः। सतताभ्यासः करणीयः। अभ्यासे बाधकतत्त्वानि प्रति वैराग्यभावं धारणीयम्। अस्यैव अपरं नाम क्रियाशीलः अस्ति। संस्कृतशिक्षणाय दीर्घकालिकाभ्यासः अपेक्षितः। अभ्यासः मौखिकः, लिखितश्चेति द्विविधो भवति। यथा एकं कठिनानां वर्णानामुच्चारणस्य, वाचनस्य च अभ्यासः। द्वे पाठस्थकठिनशब्दानां, वाक्यानां च उच्चारणाभ्यासः। त्रीणि व्याकरणसम्बद्धानां दोषाणां निवारणम्। चत्वारि अक्षरविन्यासगतानाम् अशुद्धीनां निवारणम्। पञ्च गद्यखण्डानां, पद्यानां च शुद्धोच्चारणे वाचनस्याभ्यासः। षट् संस्कृते-विचाराभिव्यक्तये भाषणस्याभ्यासः। सप्त सरलविषयान् संस्कृते अभिव्यक्तीकरणाय अभ्यासः। ग रुचेः सिद्धान्तः। छात्राणां कृते विद्यालयस्य वातावरणं रुचिपूर्णं स्यात्। यावत्पर्यन्तं छात्राणां संस्कृते अनुरागो न भविष्यति, तावत्पर्यन्तं संस्कृताध्ययनं सुष्ठु न प्रचलिष्यते। विद्यालये संस्कृताध्ययनं रुचिपूर्ण स्यात्। अयम् एकः मनोवैज्ञानिकसिद्धान्तो अस्ति यत् यस्मिन् विषये छात्रस्य अधिका रुचिर्भवति, सः तं विषयं पठनाय प्रेरितो भवति।
अन्याक्षरी वादविवाद भाषण निबंध लेखन सस्वर वाचनादिभिश्च पाठ्यसहगामिक्रियाभिः संस्कृतशिक्षणं रुचिकरं भवति। यावत् छात्रेषु सक्रियरुचिर्न भविष्यति तावत् शिक्षकस्य सर्वोत्तमकार्यं पूर्ण न भविष्यति। अन्यविषयमेव संस्कृतशिक्षणे अपि दृश्यश्रव्योपकरणान्युपयोक्तव्यानि। श्यामफलकस्योपयोगं यथोचितम् अधिकाधिकञ्च कुर्यात्। क्रीडाविधेः प्रयोगः कर्तव्यः। संस्कृतगद्यस्य पद्यस्य च व्याख्यानं सरलभाषायां भवेत्। अध्यापकः छात्रैः साकं स्नेहेन सहानुभूत्या विषयप्रयोजनपुरःसरं च व्यवहारं कुर्यात्। अतः संस्कृतपठने पाठने शिक्षकछात्रयोश्च उभयोरपि रुचिः आवश्यकी वर्तते। घ सक्रियतायाः सिद्धान्तः। शिक्षणे सक्रियता सहायिका भवति। सक्रियता मानसिकविकासे तीव्रगतिमा दधाति। अध्यापकः सरलसंस्कृते स्वविचारान् वक्तुं छात्रान् प्रेरयेत्। पाठ्यविषये विविधान् प्रश्नान् प्रष्टुम् अवसरं कल्पयेत्। संस्कृतशिक्षणसम्बद्धासु पाठ्यसहगामिक्रियासु भागं स्वीकर्तुं पुस्तकालयात् सरलसंस्कृतपुस्तकान्यादाय पठितुञ्च छात्रान् उत्साहयेत्। भाषाशिक्षणप्रक्रियायां छात्राणां सक्रियता नितरामुपकरोति। छात्राः अधिकतमं यथा प्रश्नान् पृच्छेयुः तथा प्रेरणा प्रदेया। छात्रेभ्योऽपि भाषणाय अवसरः देयः। न मौखिककार्यस्य सिद्धान्तः। भाषाध्ययनस्य कार्यं श्रवणेन्द्रियेण जिह्वया च आरभ्यते। छात्रः प्रारम्भे श्रवणस्य भाषणस्य च अभ्यासं करोति। ततः परमेव वाचनं लेखनञ्च स्यात्। प्रथमतः व्यावहारिकशब्दावलिं लोकोक्तिश्च शिक्षेत्। मौखिकाभिव्यक्तिमपि कुर्यात्। महर्षि जैमिनी महोदयेन मीमांसादर्शने श्रोत्रग्रहणेः अर्थे लोके शब्दः प्रसिद्धः संसारे शब्दस्यार्थः श्रवणमेव स्वीक्रियते। अनेन अवबोधनस्य दृष्ट्या श्रवणं महत्त्वपूर्ण वर्तते। श्रवणं मननं निदिध्यासनम् इत्यस्मिन्नेव क्रमे करणीयं ये हि मानवः ज्ञानवान् भवति। एवञ्च छात्राः सक्रियाः। उच्चारणे शुद्धता व्याकरणस्य अनुवादस्य च नियमैः अवगताः भवन्ति। लिखितकार्यं मौखिककार्यस्याधारतया स्यात्। च अनुपातस्य क्रमस्य च सिद्धान्तः। संस्कृतभाषाशिक्षणस्य अनेकानि उद्देश्यानि भवन्ति। संस्कृते भावाभिव्यक्तिक्षमता भावग्रहणक्षमता च सर्वोत्तमम् उद्देश्यं मन्यन्ते। क्रमस्य अनुपातस्य च सिद्धान्तानुसारेण संस्कृतशिक्षणे प्रथमं मौखिककार्यं ततः लिखितकार्यं च भवेत्। प्रारम्भिकस्तरे मौखिककार्यस्य प्रधानता भवेत्। माध्यमिकस्तरे पाठ्यपुस्तकाधारे व्याकरणज्ञानं कारयेत्। उच्चस्तरे तुलनात्मकाध्ययनम् अनुवादं रचनाकार्याणि च अधिकानि स्युः। शुद्धोच्चारणस्य शुद्धलेखनस्य च अभ्यासं कारयेत्। छ बहुमुखी सिद्धान्तः। संस्कृतशिक्षणस्य प्रयासः बहुमुखः स्यात्। तस्य उद्देश्यस्य पूर्णतया प्राप्तिः स्यात्। कारकशिक्षणे करण अपादानकारकयोर्मध्ये विद्यमानं भेदं बोधनाय समस्तोदाहरणानि छात्राणां पुरतः उपस्थापनीयानि। उद्देश्यपूरणाय निम्नोक्ताः विषयाः अवधेयाः। यथा एकम् उदाहरणानां प्रत्युदाहरणानां च प्रस्तुतीकरणेन सामान्यनियमस्य प्रमाणीकरणम्। द्वे सरलविचाराणाम् उदाहरणानां प्रस्तुतिः सामान्यनियमस्य व्याख्यानम्। त्रीणि छात्राणां पाठ्यपुस्तके विद्यमानानाम् उदाहरणानां परिशीलनम्। चत्वारि संस्कृतात् मातृभाषायामनुवादकार्ये नियमस्य अनुसरणम्। पञ्च मौखिककार्येण साकं लिखितकार्यमपि सम्पादनीयम्। ज स्वतन्त्रतायाः वैयक्तिकविभिन्नतायाश्च सिद्धान्तः। छात्रेषु वैयक्तिकभिन्नता भवति। कक्ष्यायां प्रायः त्रिविधाः छात्राः भवन्ति। कुशाग्रः सामान्यः मन्दबुद्धिभेदात् व्यक्तिगतक्षमतानाम् आधारेण अस्याः ज्ञानं भवन्ति। अतः शिक्षकेन उच्चारणवर्तनी व्याकरणदोषाणां निदानं कृत्वा उपचाराय पृथक् पृथक् अभ्यासमालाः निर्मितव्याः। याभिः कुशाग्रबालकाः उन्नतेः अवसरा प्राप्नुयुः। सामान्यबालकाः उन्नतेः मार्गे अग्रसरेयुः तथा च मन्दबुद्धिबालकाः अधोगतिं प्राप्ति न गच्छेयुः। संस्कृतभाषायामधिकारं प्राप्तुं कक्षायाः विद्यालयस्य परिवारस्य च वातावरणं समीचीनं स्यात्। स्वतन्त्रवातावरणे छात्राणां जिज्ञासा तीव्रा भवति। तथा छात्राः आत्मप्रकाशनाय उन्मुखाः भवन्ति। वादविवादः पत्रव्यवहारः चर्चा वार्तालापः इत्यादिभिः माध्यमैः छात्राः आत्मप्रकाशनं कुर्वन्ति। मनोविज्ञानानुसारं योग्यता रुचिः प्रवृत्तिः अभिवृद्धिः शारीरिकमानसिकक्षमता संवेगाः इत्यादीनाम् आधारेण छात्रेषु विभिन्नता उत्पद्यते। अतः शिक्षकः वैयक्तिकभिन्नतायाः सिद्धान्तमाधृत्य शिक्षयेत्। झ भावनात्मक अभिव्यक्तेः सिद्धान्तः। अस्मिन् सिद्धान्ते अध्यापकः मूलपाठस्य पूर्व स्वयम् अध्ययनं करोति सस्वरं पठति च।
कक्ष्यां यदा शिक्षकेन मूलपाठस्य वाचनं क्रियते तदा छात्राः शृण्वन्ति तदनन्तरं छात्राः तस्य पाठस्य शिक्षकभावानुगुणं वाचनं कुर्वन्ति। इत्थं शिक्षार्थीनां विश्वासः सुदृढः भवति, अशुद्धयः च दूरीभवते। संस्कृतशिक्षणे विशेषज्ञता प्राप्त्यर्थं भावात्मक अभिव्यक्तेः महत्त्वपूर्ण वर्तते। संस्कृतं प्रति अनुरागभावनायाः उन्मेषणं कृत्वा सतताभ्यासस्य अवसरः छात्राणां कृते प्रदेयः। विद्यालयेषु छात्राणां कृते लेखनं विलिख्य, वार्तालापकरणं, गीतं गायित्वा, तर्कणं तर्कयित्वा अधिगमस्य अवसरः प्रदेयः। अयम् अध्यापकः विद्यालयेषु विभिन्नसाहित्यिकगतिविधीनाम् आयोजनं कृत्वा छात्राणां भावनात्मकभिव्यक्तेः संवर्धनं करणीयम्। 1. भावाभिव्यक्तेः प्रोत्साहनम्। 2. मौखिककार्यम् अधिकाधिकं कारयेत्। 3. शुद्धलेखनस्य अवसरः प्रदानीयः। 4. छात्राणां शब्दकोशं वर्धापनाय सहयोगः करणीयः। 5. व्याकरणस्य ज्ञानं परिपुष्टं करणीयम्। एकता सहभागितायाश्च सिद्धान्तः। अत्र सर्वेषां विषयाणां परस्परं समन्वयः भवति। एकता एवं परस्परसहभागितापूर्णमनोभावेन अध्ययनं क्रियते। अस्मिन् सन्दर्भे मौखिकलिखितकार्याणि एकस्मिन् समये एव कारणीयानि। अर्थात् एकस्य उद्देश्यस्य पूरणाय तदुद्देश्यसम्बद्धानां सर्वेषां विषयाणामुपरि ध्यानं प्रदेयम्। वर्णशब्दवाक्यानां सम्यक् ज्ञानाय प्रयत्नः समाश्रयणीयः। 1. समवेतस्वरेण श्लोकानां बालगीतानां च वाचनं कारयेत्। 2. सम्भाषणशिबिराणाम् आयोजनम्। 3. संस्कृतशिक्षणे क्रीडासिद्धान्तस्य उपयोगिता। 4. जटिलवाक्यानाम् उच्चारणाभ्यासस्य अवसरः प्रदेयः। 5. अन्त्याक्षरीवादविवादः भाषणनिबन्धलेखन सस्वरवाचनादिभिश्च सहगामिक्रियाभिः संस्कृतशिक्षणं रुचिकरं भवन्ति। पाठ्य शिक्षणसूत्राणि। क. सरलात् काठिन्यं प्रति। ख. ज्ञातात् अज्ञातं प्रति। घ. पूर्णर्णात् अंशं प्रति। विशेषात् सामान्यं प्रति। ग. स्थूलात् सूक्ष्मं प्रति। शिक्षणसूत्राणि हि शिक्षणं सरलं, सरसं, रुचिकरं, सुग्राह्यञ्च स्यात् इत्यस्मिन् सन्दर्भ मनोवैज्ञानिकाधारैः अनेकानि शिक्षणसूत्राणि संस्कृताध्यापने सन्ति। शिक्षणसूत्राणि एतादृशानि सरलानि सन्ति ये हि अध्यापकः स्वशिक्षणं सफलतापूर्वकं करोति। तानि यथा 1. ज्ञातादज्ञातं प्रतिः। प्रतिदिनं नवार्जितं ज्ञानम् अन्यस्मिन् दिने नवीनपाठस्य कृते पूर्वज्ञानं भवति। छात्राणां पूर्वज्ञानस्य, पूर्वानुभवस्य च आधारेण नवीनपाठस्य, विषयस्य वा अध्यापनमत्र अन्तर्भवति। संस्कृतशिक्षणे विशेषतः व्याकरणपाठे छात्राणां पूर्वानुभवस्याधारेण नूतनविषयाणाम् अध्यापनं सुकरं भवति। अर्थात् अज्ञातविषयस्य ज्ञानप्राप्तये ज्ञातविषयः सहायको भवति। पूर्वज्ञानात् परं नवीनं ज्ञानं प्रदेयम्। 2. सरलात् कठिनं प्रतिः। ज्ञातविषयः सरलो भवति, अज्ञातश्च कठिनः। शिक्षकः सरलं विषयं प्रथमं पाठयेत्, ततः परं कठिनविषयं पाठयेत्। इदं सूत्रं पूर्वोक्तसूत्रेण साकं सादृश्यं भजते। सरलानि लघूनि वाक्यानि प्रथमं पाठयेत्। उपमालङ्कारं पाठित्वा रूपकालङ्कारं पाठयेत्। छन्दसि अनुष्टुप् अनन्तरम् उपजाति मन्दाक्रान्तादिवृत्तानि बोधयेत्। 3. स्थूलात् सूक्ष्मं प्रतिः। संस्कृतशिक्षणे स्थूलानि वस्तूनि प्रदर्थ्य, तेषां नाम, स्वरूपं, स्वभावश्च क्रमशः वर्णनीयः। वर्णनात्मकनिबन्धानां बोधनात् परं भावात्मकनिबन्धाः बोधनीयाः। प्रारम्भिकस्तरे बालानां सरलं स्थूलं मूर्त वा तथ्यं परिचयं च तदनु सूक्ष्मम् अमूर्तं वा करणीयम्। एतदर्थं चित्र मानचित्र प्रतिकृति अभिनय उदाहरणानां प्रयोगोऽपि करणीयः। 4. पूर्णादंशं प्रतिः। छात्रः प्रथमं समग्रं वस्तुं पश्यते, ततः परमेव तस्य दृष्टिः अवयवेषु गच्छते। मनोवैज्ञानिकदृष्ट्या विवेचनीयविषयस्य समग्रं रूपं प्रथममुपस्थापनीयं, ततः परं तस्य सूक्ष्मांशानां विवेचनं कर्तव्यम्। सम्पूर्णकथा छात्रान् श्रावयित्वा तत्पश्चात् तस्यां सन्निहितान् कठिनशब्दान् भावान् सूक्ष्मांशान् च पृथक् पृथक् रूपेण पाठयेत्। व्याकरणशिक्षणसमये सर्वप्रथमं छात्राणां समक्षं सूत्रं प्रस्तूयते, तत्पश्चात् प्रत्याहार, सूत्रार्थ, उदाहरणानि च प्रस्तोतव्यानि। 5. अनुभवात् तर्कप्रतिः। स्वानुभूतसत्यस्य अनुभवानन्तरे एव तार्किकचिन्तनं समायाते। अभ्यासानुभवाः विषयाः शिक्षणस्य आधाराः स्युः। अनुभूतविषयाणाम् आधारेण लब्धं ज्ञानं चिरं भवति। अतः अनुभवात् तर्कप्रते इत्याधारेण पाठनीयः। मनोवैज्ञानिकक्रमात् तार्किकक्रमं प्रति सूत्रं सादृश्यं भजते।
अनुभवस्य मनोवैज्ञानिकक्रमस्य सम्बन्धः छात्राणां रुचि योग्यता अभियोग्यता अभिवृद्धि सर्जनात्मकता आदिषु भापायाः चत्वारि कौशलानि च सन्ति। तार्किकक्रमस्य सम्बन्धः विषयवस्त्वादीनां व्यवस्थितक्रमेण प्रस्तुतीकरणमस्ति। षट् विशेषात् सामान्यं प्रतिः आदौ विशिष्टोदाहरणानि प्रस्तुय ततः परम् उदाहरणानां साहाय्येन नियमं बोधयेत्। इदं सूत्रम् आगमनात् निगमनं प्रति उदाहरणेभ्यो नियमं प्रति इत्यपि व्याख्यातुं शक्यते। अत्र प्रथममुदाहरणं प्रस्तूयते ततः परं सामान्यनियमः बोध्यते। व्याकरणशिक्षणे अस्य सूत्रस्य विशेषोपयोगो वर्तते। यतो हि लक्ष्यानुसारी एव लक्षणं भवति। अतः लक्ष्याणां परिशीलनेन लक्षणानां निर्माणं छात्रेभ्यः सुकरं सुबोधं रुचिकरञ्च भवति। अस्य सूत्रस्य प्रयोगः अध्यापकः भाषा व्याकरण विज्ञान गणितादीनां शिक्षणावसरे करोति। सप्त विश्लेषणात् संश्लेषणं प्रतिः आदौ विश्लेषणे समग्रस्य वस्तुनः अध्ययनं क्रियते ततः परम् एकैकस्य अवयवस्य। इदं सूत्रं पूर्णादंशं प्रति इत्यस्य विपरीतं भवति। अत्र प्रथमं विषयस्य विभिन्नाः अंशाः पृथक् पृथक् पाठ्यन्ते ततः तेषामंशानां संश्लेषणेन समग्रं स्वरूपं बोध्यते। वाक्यरचनाः सन्धयः समासाः प्रकृतिप्रत्ययज्ञानमित्यादि विषयाणां बोधने अस्य सूत्रस्य उपयोगो निर्विवादः। अष्ट अनिश्चितात् निश्चितं प्रतिः प्रारम्भे छात्राणां विभिन्नवस्तूनां ज्ञानम् अनिश्चितम् अस्पष्टञ्च भवति। ततः निश्चितं स्पष्टञ्च कर्तुमेतत् सूत्रमनुसरणीयम्। संस्कृतशिक्षणस्य विभिन्नविषयेष्वपि छात्राणामनिश्चिते ज्ञाने निश्चितत्वं सम्पादयेत् शिक्षकः। विज्ञानस्य व्याकरणस्य च सिद्धान्तानां विषये छात्रस्य ज्ञानमनिश्चितं भवति। अर्थात् बालकस्य ज्ञानम् अनिश्चितम् अस्पष्टं च भवति। अध्यापकः शनैः शनैः तत्र परिपक्वतां स्पष्टतां च आनयति। निष्कर्षः उपर्युक्तशिक्षणसूत्राणि शिक्षकाणां पथप्रदर्शकानि भवितुमर्हते। अध्यापने एतेषां सूत्राणां प्रयोगः कर्तव्यः। अनेन वैज्ञानिकरीत्या एव छात्रस्य ज्ञानं व्यवस्थितं स्थायित्वं च भवितुमर्हते।